व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य तृतीयपादस्य विचारः चलति। अद्य पूर्वं क्रीतवत् परिमाणात् इति सूत्रस्य विचारः क्रियते। तत्रादौ अत्र काशिकादृष्ट्या एतत्सूत्रस्य विषये विचारः भवति। प्राग्वतेष्ठञ् इत्यत आरभ्य क्रीतार्थे ये प्रत्ययाः परिमाणाद् विहिताः ते विकारे अतिदिश्यन्ते। अत्र प्राग्वतेष्ठञ् इति सूत्रात् आरभ्य अत्र यानि तत्र सूत्राणि सन्ति तैः सूत्रैः ये च प्रत्ययाः विहिताः येष्वर्थेषु विहिताः सन्ति तत्र ते सर्वेऽपि प्रत्ययाः ये कृतार्थे प्रत्ययाः ते परिमाणात् ये कृतार्थे ये प्रत्ययाः परिमाणात् विहिताः ते विकारेऽपि भवन्ति इत्यर्थः। अर्थात् विकारेऽपि तेषाम् अतिदेशः तादृशः भवति इति तात्पर्यं वर्तते। अत्र प्राग्वतेष्ठञ् इति यत् सूत्रं वर्तते तत्र कीदृशं स्वरूपं वर्तते तावत् पूर्वं विचारयामः। तत्र प्राग्वतेष्ठञ् इति यत् सूत्रं तत्सूत्रं पंचमाध्याये वर्तते। अनन्तरं तत्रैव अग्रे सूत्रं वर्तते तत्सूत्रमस्ति क्रीतात् तत्र प्राग्वतेष्ठञ्। तो प्राग्वतेष्ठञ् इति सूत्रं यथा उक्तमासीत् यत् क्षम्यतां तावत्
प्राग्वतेष्ठै इत्यत आरभ्य क्रीतार्थे ये प्रत्ययाः परिमाणात् विहिताः ते विकारेऽपि तेषां प्रयोगः भवति इति एतेषां तात्पर्यं वर्तते। परिमाणात् क्रीत इव प्रत्ययः भवन्ति इति तात्पर्यम्। तस्य विकारः इत्येतस्मिन् विषये इति सूत्रस्य तात्पर्यम् अत्र काशिकाकारेण विहितम्। एतत् सूत्रम् अणादिप्रत्ययानाम् अपवादः वर्तते। अत्र परिमाणत्वेन कस्य ग्रहणम् इति जिज्ञासायाम् उच्यते। परिमाणवाचकः ये शब्दाः ते तु गृह्यन्त एव, संख्यापि परिमाणग्रहणेन गृह्यते, न रूढिपरिमाणमेव। अतएव निष्केण क्रीतं नैष्किकम् एवं निष्कस्य विकारः नैष्किकः। शतेन क्रीतं शत्यं शतिकम्, शतस्य विकारः शत्यः शतिकः सहस्रम्। तत्र निष्क शब्दः तत्र परिमाणवाची वर्तते, किन्तु शत शब्दः संख्यावाची वर्तते, सहस्र शब्दः संख्यावाची वर्तते। फलतः एतेभ्यः अपि तत्र संख्यावाचकेभ्यः अथ च अत्र परिमाणवाचकेभ्यः विकारार्थे अयम् एते प्रत्ययाः भवन्ति। ठञ् प्रत्ययः, अण प्रत्ययः, अन्ये च प्रत्ययाः वर्तन्ते। अत्र क्रीतवत् परिमाणात् इत्यत्र वत् ग्रहणस्य किं तात्पर्यं वर्तते इति प्रश्नः उदेति। एतस्मिन् विषये काशिकाकारः वदति वतिः सर्वसादृश्यार्थः। अत्र वत् प्रत्ययः सर्वं सादृश्यं बोधयति। किंच तत् इति जिज्ञासायाम् उच्यते। अध्यर्थपूर्वात् दिगोर्लुगसंज्ञायाम् इत्येवमादिकं यत्किमपि वर्तते सर्वम् अतिदिश्यते। तेन द्विसहस्र शब्दस्यापि ग्रहणं भवति। द्विसहस्रेण क्रीतं, द्विसहस्रस्य विकारः द्विसहस्रः, द्विकनिष्कः तद् द्विकनिष्केन क्रीतं द्विनैष्किकम्। एवं रूपेण एते प्रयोगाः अत्र साधिताः। अत्र द्विनिष्क इति शब्दाभ्यां द्वित्रिपूर्वान् निष्कात् इति सूत्रेण पक्षे लुक् भवति। प्रत्यसे द्विनिष्कः इति भवति। यदा लुक् न भवति तदा द्वैनिष्किकः। एवमेव द्विसहस्रः वस्तुतः द्विसहस्रः इति रूपं भवति अत्र अण् प्रत्यये कृते सति। किन्तु अत्र संख्यायाः संवत्सरसंख्यस्य च इति सूत्रेण उत्तरपदस्य वृत्तिः भवति। अथ च तत्र पक्षे लुक् भवति तस्य दुगोर्लुगसंज्ञायाम् इत्यादि। अस्मात् हेतु अत्र द्विसहस्रः द्विनिष्कः द्विनैष्किकः इति भवति। अत्र उत्तरपदवृत्तिः उभयत्र वर्तते। एवं एतस्य तात्पर्यम् अत्र काशिकाकारेण बोधितं वर्तते। पश्यामस्तावद्वयं भाष्यग्रन्थम्। भाष्यकारः अत्र किं कथयति। अत्र भाष्यकारः अत्र एतदेव विचारयति यत् अत्र परिमाणात् कथं तत्र विकारावयवयोः अर्थयोः एते प्रत्ययाः भवन्ति। कथमिदं विज्ञायते क्रियते ये प्रत्ययाः विहिताः ते भवन्ति परिमाणात् विकारावयवयोः इति। अर्थात् क्रीतार्थे ये प्रत्ययाः विहिताः ते प्रत्ययाः परिमाणवाचकात् शब्दात् विकारार्थे अवयवार्थे च भवन्ति इति एतस्य विज्ञापनं किमर्थं वर्तते इति प्रश्नः। एतद्विषये अत्र भाष्यकारः समादधाति। न तत्र पूर्वं विकल्पमपि तत्र प्रस्तौति। आहोस्वित् परिमाणात् क्रीते ये प्रत्याभिहिताः ते भवन्ति विकारावयवयोः। अत्र क्रीतवत् परिमाणात् इत्यस्य मुख्यं तात्पर्यं किमर्थं। क्रीतार्थे ये प्रत्याभिहिताः ते भवन्ति परिमाणात् विकारावयवोः इति एतत् तात्पर्यं वर्तते सूत्रस्य।
अथवा परिमाणात् क्रियते ये प्रत्ययाः विहिताः ते प्रत्ययाः विकारार्थे अवयवार्थे च भवन्ति। अत्र कः अर्थः स्यात्? अत्र विकल्पत्वये कः अर्थः सिद्धान्तसम्मतः इति प्रश्नः। भाष्यकारः कथयति कोऽपि अर्थः भवतु नाम प्रथमो वा अर्थः स्यात् द्वितीयो वा स्यात्, अनेन किम् आयातम्? अर्थः करणीयः, अयम् अर्थः वा स्वीक्रियते, अपरो अर्थो वा स्वीक्रियते। अत्र कस्यचिदपि अर्थस्य स्वीकारे बीजं मुख्यं बीजं किं वर्तते? किमपि भवितुम् अर्हति बीजाभावात्, अथवा पर्यायापत्तिः स्यात्। पूर्वम् अयम् अर्थः स्वीकरणीयः, अनन्तरम् अन्यः अर्थः स्वीकरणीयः इति विचिकित्सायाम् अत्र उच्यते यदि विज्ञायते क्रियते ये प्रत्याभिहिताः ते भवन्ति परिमाणात् विकारावयवोः इति, तर्हि केवलं प्रत्ययमात्रस्यैव स्थितिः स्यात्। प्रत्ययमात्रं प्राप्नोति। सम्पूर्णाः प्रत्ययाः ये तत्र विहिताः सर्वे प्रत्ययाः तस्युः विकारार्थे अवयवार्थे च। एवमुच्यते चेत् अथ विज्ञायते परिमाणात् क्रियते ये प्रत्ययाः विहिताः ते भवन्ति विकारावयवयोः, तो अर्थात परमाणवाचिकाः याः प्रकृतयः, अखिलाः प्रकृतयः परिमाणवाचिकाः, ताभ्यः क्रियते ये प्रत्ययाः विहिताः ते भवन्ति विकारावयवोः एतत्स्वरूपं वत् स्यात्। तदा तु प्रकृतिमात्रात् प्राप्नुवन्ति। अर्थात प्रत्येकं प्रकृतेः एतेषां समेषां प्रत्ययानां प्राप्ति भवितुमर्हेत्। तर्हि किं करणीयम्? अत्र किञ्चित् विचारणीयः वर्तते प्रदीपग्रन्थो। प्रदीपकारः अत्र वदति बुद्गैः क्रीतं मौद्गिकं क्रियते ठक् प्रत्ययः विहितः शूर्पस्य विकारः इत्यत्र प्राप्नोति। अत्र प्रत्ययमात्रं प्राप्नोति इत्यस्य विषये अत्र अयं दोषः दत्तः वर्तते। प्रकृतिमात्रात् प्राप्नुवन्ति इति विग्रहे अत्र शूर्पादय अन्यतरस्याम् अत्र अय प्रत्ययः ठय प्रत्ययः च भवति। तो अत्र अय ठयौ हलस्य विकारः इत्यत्रापि प्राप्नुवतः। एतद्विषये कश्चन एकदेशी संवाद ददाति क्रीतवत् परिमाणात् अंगम च क्रीतवत् इति वक्तव्यम्। अंगम च क्रीतवत् भवति। भाष्यकारः कथयति तत्तर्हि वक्तव्यम्, भाष्यकारः संवाद न वक्तव्यम्। अत्र अंगम च क्रीतवत् इति वक्तव्यम् इति एतस्य मुख्यं तात्पर्यं किमस्ति? किमर्थम् अयं पक्षः उपस्थापितः भगवता भाष्यकारेण एकदेशितया? तस्मिन् विषये प्रदीपकारः विचार्यति। सः कथयति कालभ्यो भवत् इत्यत्र यत् किमपि कथितं तत्रैव उक्तम् अस्ति सिद्धं तु उभय निर्देशात्। तो सिद्धं तु उभय निर्देशात् इत्यनेन तस्यैव विधानम् अनेन प्रतिपाद्यते, तदेव अनेन प्रतिपाद्यते। अंगग्रहणेन उपस्थितत्वात् परिमाणमेव गृह्यते, अन्यस्य ग्रहणं न भवति। तेन एतस्य अयम् अर्थः सम्पद्यते क्रीर्थार्थे यथा परिमाणम् अंगम यथा च परिमाणात् प्रत्ययः तथैव विकारेऽपि परिमाणम् अंगम प्रत्ययश्च विहितः भवन्ति, प्रत्ययाश्च विहितः भवन्ति। तेन यस्मात् परिमाणात् क्रियते यः प्रत्ययः तस्मादेव परिमाणात् विकारेऽपि सः अर्थः भवति इति वस्तुतः एतस्य तात्पर्यम् आयाति। भाष्यकारः कथयति न वक्तव्यं क्रियते परिमाणात् इत्येव अन्यतर विशेषणत्वे परिमाणस्य सिद्धे वति निर्देश सर्वसादृश्य परिग्रहार्थात् उभय विशेषणं परिमाण ग्रहणम् अर्थादेव भविष्यति, पृथक्तया किमपि विधानम् अनावश्यकमेव इति भगवतः भाष्यकारस्य तात्पर्यं वर्तते। अग्रे तावत् भाष्यकारः विचारयति क्रीतवत् इति वति निर्देशोऽयं। क्रीतवत् इत्यत्र
तेन तुल्यं क्रिया चेत वति, अत्र कृत शब्दात् वति प्रत्ययः। तर्हि तेन किमायातम्? यदि च याभ्यः प्रकृतिभ्यः येन विशेषणेन क्रियते प्रत्ययः विहितः ताभ्यः प्रकृतिभ्यः तेनैव विशेषणेन परिमाणात् विकारावयवो भवन्ति ततः अमीकृतवत् कृतास्य। अर्थात कृतवत् इत्यस्य तात्पर्यं कदा भवति? तदा उच्यते यदि च याभ्यः प्रकृतिभ्यः येन विशेषणेन क्रितार्थे प्रत्ययः विहितः वर्तन्ते ताभ्यः एव प्रकृतिभ्यः तेनैव विशेषणेन परिमाणवाचकात् शब्दात् विकारार्थे अवयवार्थे च प्रत्ययः भवन्ति इति अर्थः तस्य निष्पद्यते। अतः एते समेपि प्रत्ययः क्रीतवत् कृताः अभिमताः स्युः इति एतस्य तात्पर्यं भवति। अथ हि प्रकृतिमात्रादवासिः प्रत्ययमात्रं वा स्यात् नामीकृतवत् कृत्ययः स्युः। यदा प्रकृतिमात्रा स्युः अथवा प्रत्ययमात्रं वा स्यात् तदा एते प्रत्ययाः क्रीतवत् कृताः न स्युः। अस्माद्धेतोः अयमेव पक्षः स्वीकरणीयः यत् याभ्यः प्रकृतिभ्यः येन विशेषणेन क्रियते प्रत्ययाः कथिताः वर्तन्ते विहिताः वर्तन्ते ताभ्यः प्रकृतिभ्यः तेनैव विशेषणेन परिमाणात् विकारावयवो प्रत्ययः भवन्ति तदैव तेषां तादृशं स्वरूपम् अत्र स्यात्। अग्रे तावत् भाष्यकारः विचारयति अणो वृद्धान् मयट्। अत्र उच्यते वृद्धसंज्ञकाः ये शब्दाः वर्तन्ते तेभ्यः अण प्रत्ययं प्रवाद्य मयट् प्रत्ययः भवति। तो अण प्रत्ययस्य प्रवाधनं केन हेतुना भवति इत्यविचारणीयं वर्तते। तत्र भगवता भाष्यकारः कथयति विप्रतिषेधेन अण प्रत्ययम् तत्र परत्वात् बाधते मयट् प्रत्ययः इति तात्पर्यम्। किन्तु विप्रतिषेधः कुत्र भवति? अन्यत्र लब्धावकाशो एकस्मिन् युगपत् प्रवृत्तिः विप्रतिषेधः तुल्यबल विरोधः इति तत्र शास्त्रे समागतम्। अत्र अणः अवकाशः कः? मयटः अवकाशः कः? तत्र अणः अवकाशः तितिण्डीक इति शब्दे तेन तैत्तिण्डीकम् इति रूपं निष्पद्यते। मयटः अवकाशः तत्र काष्ठमयम् इति वर्तते। अत्र शाक इति शब्दे उभयस्य प्राप्तिः मयट् प्रत्ययस्य प्राप्तिः वर्तते अण प्रत्ययस्य प्राप्तिः वर्तते। तेन अत्र शाकस्य विकारः शाकमयम् इत्यत्र मयट् प्रत्ययः एव भवति अण प्रत्ययः न भवति। परत्वात् अण प्रत्ययं प्रवाद्य अत्र मयट् प्रत्ययः प्रवर्तते इति तात्पर्यम्। अग्रे तावत् विचारः भवति ओरयोनुदात्तादेरञश्च अर्थात् ओरै इति सूत्रेण यः अय प्रत्ययः प्राप्नोति अनुदात्तादेश्च इति सूत्रेण यः अय प्रत्ययः प्राप्नोति। अत्र उक्ताभ्यां सूत्राभ्यां प्राप्तः यः अय प्रत्ययः तम अय प्रत्ययं परत्वात् प्रवाद्य अत्र मयट् प्रत्ययः भवति। यथा ओर इत्यत्र अरडु इति शब्दः वर्तते यस्य अय प्रत्यय कृते सति आर्डवम् इति रूपं भवति। तो मयटः एव सस्यात्। एवं दारु इति शब्दः इह मयट् इत्यस्य प्राप्तिः वर्तते ओर इति सूत्रस्यापि प्राप्तिः वर्तते। तत्र केवलं मयट् प्रत्ययः भवति न दारुमयम् इति रूपं भवति। एवं अनुदात्तादि यः शब्दः तस्मात् अय प्रत्ययः भवति यस्य अवकाशः कौलवम् इति रूपं वर्तते। कुवल इति शब्दात् कुवलस्य अवयवः कौवलः तं कौवलम्। एवं जरदवृक्ष शब्दः वर्तते जरदवृक्षस्य तत्र विकारः जारद्वृक्षम् इति भवति। अवयवं वा अत्र
मयटः एव प्राप्तिः भवति यथा आम्रमयम् इति भवति। तो एवम् एतस्य विचारः अत्र कृतः भवति। मयटः प्राण्याय विप्रतिषेधेन, मयटः प्राण्याय भवति विप्रतिषेधेन, प्राण्यो अवकाशागार्द्रम मयटः स एव, अर्थात आम्रमयम् इत्यादयः उदाहरण विशेषा सन्ति। अतः गार्द्रम इति रूपं भवति अय प्रत्येकस्य। अत्र मयटः स एव प्राप्नोति। अत्र इहुवयं यथा चाश्रमयं भासमयम्, अत्र एवं अत्र उचितं वर्तते। प्राण्याः अत्र वर्तते गृध्र शब्दात् अत्र अणप्रत्यय गृध्रस्य अवयवः विकारो वा गार्ध्यम् इति भवति। मयटः तत्र प्रयोगः स एव दारुमयम् इत्यादि, तत्र दारुमयम् इति वर्तते, अथवा अन्यद् वर्तते मयटः अत्र आम्रमयम् इत्यत्र, या स एव इति पूर्वम् उक्तम् आसीत् काष्ठमयम् इति मयटः अवकाशः सामान्यरूपेण इहुभयं प्राप्नोति। आम्रमयम् इत्यत्र एवं मयटः प्राण्यम् इत्यत्र गार्धम् इति भवति, मयटः तत्र काष्ठमयम् इति स्वरूपं वर्तते। चाष् शब्दात् भाष् शब्दात् उभयोः प्राप्तिः भवति। प्राण्य भवति विप्रतिषेधे, तेन चाशं भासम् इत्येव रूपं निश्चित्यते। एतस्य विषये विचारयन् भाष्यकारः एतस्य खण्डनं विदधाति। सः कथयति न वा अनवकाशत्वात् अपवादः मया। अत्र अनवकाशत्वात् मयट अपवादः भवति, विप्रतिषेधात् परत्वात् तत्प्रत्ययं न बाधते, अपि तु अबाधत्वात् बाधते। न वा एष युक्तः विप्रतिषेधः, अथ यो अयम् अयः मयटश्च, अत्र अय प्रत्ययमादाय अट प्रत्ययमादाय अत्र कश्चन विप्रतिषेधः नास्ति। अतः अत्र परत्वात् बाधः न भवति मयट अय प्रत्ययस्य, अपि तु अपवादत्वात् भवति। किं कारणम्? अनवकाशात् अपवादो मयट वर्तते। इति मयटः अवकाशः एव न स्यात्, सर्वत्र अय प्रत्ययस्य विधानं स्यात् अवयवे तत्र एवं विकारार्थे च। अनवकाशात् अबाधः मयट, अनवकाशः मयट सावकाशम् अयं बाधिष्यते। स कथम अनवकाशः? यद अनुवर्तन्ते शैषिकाः, यद शैषिकानाम् अनुवृत्तिर्भवति तेन अत्र अनवकाशत्वं वर्तते। अथ निवृत्ताः शैषिकाः, यदा वृत्राः तत्र निषिद्धः वर्तते, अत्र निवृत्तः वर्तते। अत्र निवृत्ताः शैषिकाः, वृद्धम् आदिदातं मयटः अवकाशः, वृद्धम् आदिदातं मयटः अवकाशः वर्तते। एवं अत्र सह मयट यथैव ओरय अनुदात्तादि रयं च बाधते एवमेव प्राण्ययम् अपि बाधेत। अग्रे तावत् विचारयन् कथयति भाष्यकारः एकदेशी विषयमादाय तस्मान् मयड विधाने प्राणि प्रतिषेधः पूर्वोक्तात् विचारात् इति ज्ञायते यत् मयड विधाने प्राणिभ्यः प्रतिषेधो वक्तव्यः। अर्थात् प्राणिवाचिकः वाचकः यः शब्दः तस्मान् मयट प्रत्ययस्य विधानं भवति। प्रश्नः भवति अयं निर्देशः नियमो वा करणीयो वा न वा करणीयः। तत्र जनाः कथयन्ति साधवः एव तस्मिन् विषये यत् मयड विधाने प्राणिभ्यः प्रतिषेधो वक्तव्यः। मयड विधाने प्राणवाचकाः ये शब्दाः सन्ति तेभ्यः प्रतिषेधः, अर्थात् तेभ्यः मयट प्रत्ययस्य विधानं भवति। प्रश्नः भवति अयं नियमः स्वीकरणीयः वा कथनीयो वा, स तर्हि वक्तव्यः। भाष्यकारः भवति न वक्तव्यः, तथा वदति भाष्यकारः।
अतः कथम एतत् क्रियते भाष्यकारः समाधाय मध्ये अपवादाः पूर्वान् विधीन् बाधन्ते इत्येवम् अयं मयट् ओरे अनुदात्ते रयं च बाधिष्यते। यतो हि मध्ये पठिता ये अपवादाः ते स्वान् स्वस्मात् पूर्वान् विधीन् बाधन्ते। तत् पूर्वविधः के सन्ति? ओरे इति सूत्रेण प्राप्तम्। एवमेव अनुदात्तादे रयं बाधिष्यते प्राण्यायं च न बाधिष्यते। तस्य पश्चात् पठितत्वात् ओरै इति सूत्रम् अनुदात्ते रयम् इति सूत्रद्वयम् अत्र बाधते। अग्रे तावदुच्यते अन्या परिभाषा अत्र उपस्थापिता। पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते इत्येवम् अयम् अणम् अयम् बाधिष्यते मयटं न बाधिष्यते। मध्ये अपवादाः पुरस्तात् अपवादाः इति मा अनुवृत्तं शैषिकाः। अत्र शैषिकानाम् अनुवर्तनं न भवति। अतः पुरस्तात् अपवादाः अनन्तरान् विधीन् बाधन्ते इत्येवम् अयम् अण अयम् बाधिष्यते। अर्थात अनया परिभाषया अण प्रत्ययः तत्र बाधते। अय प्रत्यय अण प्रत्ययः अय प्रत्ययं बाधिष्यते। अग्रे तावदुच्यते अनुदात्तादेरयः प्राण्यय विप्रतिषेधेन। अर्थात अनुदात्तादिभ्यः प्राणिवाचिभ्यः अनुदात्तादे अयः प्राण्यय भवति विप्रतिषेधेन। अनुदात्तैर् प्राप्तः यः अय प्रत्ययः तं प्रबाध्य परत्वात् प्राण्यय प्रत्ययः भवति। अर्थात प्राणिवाचकेभ्यः यः अय प्रत्ययो सः प्रत्ययः भवति। कथं भवति? विप्रतिषेधेन परत्वात् प्रबाध्य इत्यर्थः। अनुदात्ते रय इत्यस्य अवकाशः वर्तते जरद वृक्षः इति शब्दः, तेन तस्य विकारः जारद वृक्षम् इति भवति। अत्र प्राण्ययः स एव, प्राण्यय विषयेपि स एव भवति। अग्रे तावदुच्यते यथात्र शब्दः वर्तते अनुदात्तादेन यस्मात् विहितः। अत्र जरद वृक्ष शब्दः। तो जरद वृक्ष इति शब्दे अयं प्रत्यय सति जारद वृक्षम् इति रूपं भवति। और प्राण्यायः स एव, प्राण्यायः तत्र स एव अयं प्रत्ययः भवति। किन्तु इह उभयं प्राप्नोति कपोतः कापोतं। कपोत शब्दात् तत्र यादृशः विचारः अत्र क्रियते यत् प्राण्याः स एव भवति। इह उभयं प्राप्नोति कपोतः कापोतम्। यतो हि अत्र प्राण्यय भवति विप्रश्येते, प्राणिवाचनः शब्दात् अत्र अयं प्रत्ययः परत्वात् भवति इति तात्पर्यं वर्तते। प्रश्नः पुनः स एव जागर्ति। कः पुनरत्र विशेषः? तेन वा सति अनेन वा। अर्थात तेन अयं प्रत्यय कृते तस्य विधानं करणीयं वा, पश्चात् या पठ्यते तस्य विषये करणीयं वा, किम् अत्र वैशिष्ट्यम्? एतस्मिन् विषये उच्यते कः पुनः अत्र विशेषः तेन वा सति अनेन वा। तो सापवादः स विधि अयं पुनः रिपवादः। अत्र अयं विधि अनुदात्तादे इत्यादि सूत्रैः विहितः यः वर्तते स सापवादः, तस्य उत्सर्गशास्त्रं वर्तते। तत्र अग्रे तावत् अत्र तत्र अयं विधिः यः वर्तते अनेन सूत्रेण विहितः सः निरपवादः। पूर्वविधिः यः वर्तते स सापवादः विधि इति विशेषः उभयोः विध्योः। यदि तेन स्यात् इह न स्यात् स्वविधौ
विकारः शौवा विधम इति न भवति। श्वाविधि इति शब्द से किं तात्पर्य? तो एवं अत्र विषय उच्यते सापवादः सविधि पुनः पुनः अयं पुनः निरपवादः विधि। अत्र सापवादः अर्थात् मयटा परत्वात् बाध्यमानत्वात् सापवादः, अयं पुनः निरपवादः विधि। अनेन परत्वात् मयटः बाधनात् अतः निरपवादः। एवं रूपेण एतस्य क्रियतवत् परिमाणात् इति सूत्रस्य व्याख्यानं भाष्यकारेण विहितम्। अग्रे तावत् सूत्रं वर्तते फले लुक् इति सूत्रम्। फले लुक् इति सूत्रविषये कैयटः कथयति, नारायण क्षम्यताम्, अत्र काशिकाकारः कथयति विकारावयवोः उत्पन्नस्य फले तद्विषये विवक्ष्यते लुक् भवति। अर्थात् विकारार्थे अवयवार्थे च प्रकृतेः यः प्रत्ययः फले तद्विषये च उत्पन्नस्य विषये लिखति चेत् तर्हि तद्विषये विवक्ष्यते लुक् भवति। एवं अत्र लुक् भाव कथम अत्र स्यात् इति विषये अत्र विचारः। आमलक्या फलम् आमलकम्, आमलक्या फलम् इति विग्रहे अत्र विकारार्थे अत्र प्रत्ययः भवति, तस्य अत्र लुक् भवति आमलकम् इति। कुवलम् एवं सर्वत्र एषा व्यवस्था तत्र साधिता वर्तते। एवमेव कुवलम वदरम इति स्वरूपं वर्तते। अत्र विकारस्य स्थितिः कथं भवति अत्र इति प्रश्नः जागर्ति। तद्विषये काशिकाकारः वदति फलितस्य वृक्षस्य फलम् अवयवः भवति विकारश्च। यः वृक्षः फलितः वर्तते तस्य यत् फलं भवति सः तस्य अवयवोऽपि भवति विकारोऽपि भवति इत्यर्थः। पल्लवितस्य इव पल्लवः, यथा पल्लवितस्य वृक्षस्य पल्लवः अवयवः भवति विकारो भवति, तथैव फलितस्य वृक्षस्य फलम् अवयवोऽपि भवति विकारोऽपि भवति इति। एवं रूपेण अत्र विचारः एतस्य विषये समायातः। भाष्यकारः अत्र फले लुक् इति विषये वदति फले लुग् वचनम् अनर्थक्यं प्रकृत्यन्तरत्वात्। अर्थात् फल विषये यद् लुग् विधानं फले लुक् इति सूत्रेण क्रियते तन्न समीचीनं, कथम् अनर्थकं तत्। प्रश्नः भवति कथम् अनर्थकम्? सन्ति सूत्राणि येषां कार्याणि तथैव भवन्ति। फले लुग् वचनम् अनार्थक्यं प्रकृत्यन्तरात्, यतोहि काचन तत्र प्रकृतिः तादृशी नास्ति इति विद्यते। अग्रे तावत् तत्र उच्यते किं कारणं फले लुग् वचनम् अनर्थकम्? उच्यते प्रकृत्यन्तरत्वात्। भिन्ना प्रकृति भवति। प्रकृत्यन्तरम् आमलक शब्दः, आमलक शब्दः भिन्ना प्रकृति। आमल शब्दः भिन्ना प्रकृति, अमल शब्द एवं रूपेण अत्र वर्तते। फले अर्थः उच्यते एकान्त दर्शनात् प्राप्नोति। आमलकादि शब्दः फले न यौगिकः। आमलक्यः फलम् इति अत्र विचारः जायते। तर्हि तस्मिन् विषये प्रश्नः भवति किं कारणं? तदा उच्यते आमलकादि शब्दाः फले न यौगिकः आमलक्यः फलम् इति, किं तर्हि जाति शब्द एव तेषां विषये तथा वर्तते इति तस्य तेषां तात्पर्यम् आयाति। अतः एकान्त दर्शनात् प्राप्नोति। एवं अग्रे तावत् विचारः भवति
यत एकांत दर्शनात् प्रसंग चेत वृक्षे लुग वचनम एकांत दर्शनात् प्रसंगः इत्येवं वचना उच्यते तर्हि वृक्षे प्राप्तः यः प्रत्ययः तस्य लुग् भवति इति वक्तव्यम्। वृक्षोऽपि हि फलैकान्तः यतो वृक्षात् अपि फलम् उत्पद्यते तस्यापि तत्र फलं वर्तते एवं रूपेण अत्र विचारः संजातः। अग्रे तावत् एतस्य पादस्य भाष्यदृष्ट्या यत् अन्तिमं सूत्रं वर्तते यद्यपि एतस्य पादस्य अन्तिमं सूत्रं कंसीय परशब्दयोर्यायो लुक्च इति सूत्रं वर्तते किंतु स्वपक्षतः भाष्यकारे यह यावान् ग्रन्थः सूत्राणां प्राप्नोति तत्र लुक्च इति सूत्रस्य यः ग्रन्थः वर्तते तत् अल्पमपि वर्तते अल्पः लुप् प्रकरणे फलपाक शोषामुष संख्यान अग्रे तावदुच्यते लुप् प्रकरणे फलपाक शोषाम उपसंख्यान अत्र किमस्ति अग्रे तावदुच्यते अत्र लुप् प्रकरणे फलपाक सुषामुपसंख्यानम लुप् प्रकरणे फल शब्दः पाक शब्दः सुष शब्दः एषाम् उपसंख्यानं करणीयम् यथा व्रीहयः शब्दः एवं रूपेण एवं अत्र विचारः एतस्य सूत्रस्य वर्तते। अत्र प्रयोगाः अपि प्रदर्शिताः यथा लुप् प्रकरणे फलपाक सुषाम उपसंख्यानं कर्तव्यं यथा व्रीहयः एवं अग्रे तत्र उच्यते लुप् प्रकरणे फलपाक सुषाम उपसंख्यानं व्रीहयः यवाः माशाः मुद्गाः तिलाः एते अत्र शब्दाः त्रयः संयुक्ताः अत्र एवं अग्रे तत्र उच्यते पुष्पफलेषु पुष्पमूलेषु च बहुलं पुष्पवाचिनः अन्नवाचिनः ये शब्दाः तेषां तु नित्यं भवति पुष्पमूलवाचिनः ये शब्दाः तेषां लुप् भवति पुष्पमेलेषु भवति एवं अत्र पुष्पमूलेषु बहुलं पुष्पमूलवाचिकाः ये शब्दाः सन्ति तत्र प्रत्ययस्य लुग् भवति यथा मल्लिका करवेत्रिवरं पृथकादि शब्दाः अत्र कथिताः वर्तन्ते। एवं अग्रे तावत् विचारः भवति यत् मल्लिका करवीरं विषं मृणालम् इति भाष्यकारः पठति अत्र न भवत् न च भवत् पाटलानि मूलानि अत्र न प्रवर्तते इदं सूत्रम् किमपि न एतस्य विषये वक्तुं शक्यते। अग्रे तावदुच्यते अत्र ये पाटलवाचकाः शब्दाः वर्तन्ते मूलवाचकाः शब्दाः वर्तन्ते तेभ्यः अत्र लुप् कार्यं न भवति पाटलानि मूलानि इति निष्पद्यते। एवं अत्र एतस्य चतुर्थाध्यायस्य तृतीयपादस्य द्वितीय अन्निकस्य च अत्र पूर्णता भवति। तत्र चतुर्थाध्यायस्य चतुर्थपादस्य विषये वयं श्वः ज्ञानं करिष्यामः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।